पूर्वं व्यूयः इहैकं क्रीडुहि भोजनानि च वरीखो नमः उक्तिं यजन्ति। ॐ कुबेराय नमः। ध्यानोध्यानार्थं अक्षतान पुष्पाणि अक्षतान पुष्पाणि समर्पयामि। कीर्तिमुख के हाथ में पुनः अक्षत पुष्प, कीर्तिमुख के ध्यान। ॐ ओज च मे सह च म आत्मा च मे दर्श मे शर्म च मे वर्म च मे अङ्गानि च मे अस्थिनि च मे परुगुङ्खे च मे शरीराणि च म आयुष मे जरा च मे जघ्नेन कल्पन्ताम। ॐ कीर्तिमुखाय नमः। ध्यानोदानार्थं पुष्पाणि समर्पयामि। हाथ में पुनः अक्षत पुष्प के सर्प देवता के ध्यान कर लो। ॐ नमो अस्तु सर्पेभ्यो जे के च पृथिवी मनो जे अन्तरिक्षे जे दिवि दिव्यः सर्पेभ्यो नमः। ॐ सर्पाय नमः। ध्यानोध्यानार्थं पुष्पाणि समर्पयामि। सर्पदेवाय नमः। हाथ में बिलपत्र लेकर भगवान शिव के ध्यान करो। ॐ नमस्ते रुद्रमन्यव उतोदैकवे नमः बाहुभ्यामुददे नमः नमः शम्भवाय च मयोद्भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च। गङ्गातरङ्गरमणीय जटाकलापं गौरे निरन्तर विभूषितवाम।